वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य नवाह्निक महाभाष्ये हल्ग्रहणेषु जातिपक्ष विचारः तपरस्तत्कालस्य आदिरञ्चेन सहेत इति अंशत्रयं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति तद्वच्च हल्ग्रहणेषु इति प्रथमः अंशः। यथा अज्ग्रहणेषु जातिपक्षः एवं हल्ग्रहणेष्वपि जातिपक्षः स्वीकार्यः इति। द्वितीयः अंशः अनेकान्तो हि अनन्यत्वकरः अकारव्यक्तेः आकारव्यक्तेः स्वरूपतः भेदः वर्तते कथं तत्र इति तत्र विचारः कृतः। तद्विषये अनेकान्तो हि अनन्यत्वकरः इति समाधानमुक्तम्। तृतीयः अंशः द्रुतविलम्बितयोश्च अनुपदेशात् इति। यत्र मध्यमायां वृत्तौ पाठः वर्तते तत्र वृत्तिभेदेन द्रुतविलम्बितयोः ग्रहणं न स्यात् इति विचारः कृतः। वृत्त्या पृथक्त्वं वृत्तिपृथक्त्वं तत् नोपपद्यते इति तत्र विचारः कृतः। पञ्चमः अंशः तपरस्तत्कालस्य इति सूत्रस्य व्याख्यानं। तत्र तत्कालस्येति निर्देशः कथं संगच्छते इति प्रश्नः कृतः, तस्य समाधानमुक्तम्। षष्ठः अंशः किं पुनरिदं नियमार्थम् आहोस्वित् प्रापकम्। इदं तपर सूत्रं नियमाय वा अथवा स्वतंत्र विधिर्वा इति विचारः। अन्तिमः अंशः स्फोट निरूपणं ततः आदिरञ्चेन सहेत इति सूत्र व्याख्यानम्। एते अस्य पाठस्य मुख्याः अंशाः भवन्ति। उपोद्घातः। अक्षु जातिपक्षः स्वीकृतः। यथा तत्र जातिपक्षः तथा हल्ष्वपि जातिपक्षः ग्राह्यः। किमुक्तं तद्वच्च हल्ग्रहणेषु इति। यदि व्यक्तिपक्षः तर्हि अवात्ताम् इत्यादौ अवात् स ताम् झल् परत्वाभावेन झलो झलि इति सकारलोपः न भवेत् इति दोषः दत्तः। यदि जातिपक्षः न स्वीक्रियेत तर्हि हलाम् अन्त्वं नास्ति, अनन्त्वात् सवर्णग्राहकः न भवति। अतः आकृतिपक्षः अवश्यं ग्राह्यः। पुनः शङ्का जायते, व्यक्त्योः परस्परं भेदः वर्तते, अतः कथम् अकारेण आकारस्य ग्रहणम् इति। तस्य समाधानमुक्तम्। अनेकान्तो ह्यनन्यत्वकरः। तत्र सोऽयम् इति प्रत्यभिज्ञया अभेदः वर्तते, उच्चारणभेदेन भेदः वर्तते। परन्तु अभेदकधर्मसमानाधिकरणः भेदकधर्मः योऽयं वर्तते सः अन्यत्वकरः न भवति, अर्थात् भेदबुद्धिं नैव जनयति इति अयम् आक्षेपः। अर्थात् व्यक्त्योः परस्परं भेदः वर्तते इति योऽयम् आक्षेपः कृतः सः परिहृतः। द्रुतविलम्बितयोश्च अनुपदेशात् इति पुनः शङ्का कृता। द्रुता विलम्बिता मध्यमा इति। तत्र अनुपदेशात् आकृतिग्रहणात् सिद्धम्। यदि जातिपक्षः नाङ्गीक्रियेत
तर्हि वृत्तिभेदेन तत्र ग्रहणं न स्यात्। नाम अंसु व्यक्तिनिर्देशः, तथापि ग्रहणकशास्त्रेण वृत्तिभेदात् तेषां ग्रहणं न स्यात्। हल्षु अन्त्वं नास्ति, अतः अवश्यम् आकृतिपक्षः स्वीकार्यः इति सिद्धान्तितं वर्तते। ततः आक्षेपः कृतः, वृत्तिहेतुकं पृथक्त्वं नोपपद्यते। अर्थात् द्रुता, विलम्बिता, मध्यमा इति वृत्तित्रयं, परन्तु वृत्तिहेतुकं पृथक्त्वं वृत्तिम् आधारीकृत्य अयमस्मात् भिन्नः इति भेदबुद्धिः नैव जायते। नो चेत् खट्वाभिः तत्र ऐस् प्रसज्येत। खट्वाभिः वृत्तिभेदात् तत्र भेदः नास्ति इत्युक्तं, वृत्तिहेतुकं पृथक्त्वं नोपपद्यते इत्युक्तं। तर्हि खट्वाभिः अतोभिस ऐस् अतः इत्युक्तं, परन्तु वृत्तिभेदः नास्ति, ऐस् प्रसज्येत। तदर्थं किं वक्तव्यं? तपरनिर्देशः कर्तव्यः इति आक्षेपः कृतः। तस्य समाधानमुक्तम्, अतोभिस ऐस् अतः इति वर्तते। तपरनिर्देशः कृत एव, अपूर्वतया कर्तव्य आवश्यकता नास्ति। व्यक्तिपक्षे अन् सवर्णान् गृह्णाति इति किल, अतः प्रसज्यते। सूत्रप्रत्याख्यानपक्षे आकृतिग्रहणात् प्रसज्यते। तद्वारणाय तपरनिर्देशः अवश्यं कर्तव्यः। ततः तपरसूत्रे तत्काल निर्देशः कथम् इति विचारः पाठ्यांशे कृतः। स्फोटः प्रस्तुतः, आदिरञ्चेन इति सूत्रं व्याख्यातं वर्तते। अन्ग्रहणम् अपरिभाष्यम् आकृतिग्रहणात् इति भाष्यं पूर्वं पाठितम् एतत्। अन्ग्रहणम् अपरिभाष्यं जातिपक्षस्वीकारेण अनुदित सूत्रे अन्ग्रहणं नापेक्ष्यते, अन्ग्रहणं प्रत्याख्यातम्। तद्वच्च हल् ग्रहणेषु अर्थात् अक्षु जातिपक्षः स्वीकृतः। तद्वत् यथा अक्षु जातिपक्षः स्वीकृतः वर्णसमाम्नाये, तथा हल्ष्वपि जातिपक्षः ग्राह्यः। प्रत्याहारसूत्रे प्रत्याहारसूत्राणि अच्, अक्, अल्, हल् इत्यादीनि, तत्र व्यक्तिनिर्देशपक्षः नाम व्यक्तिपक्षः। तकार व्यक्तिः तत्र निर्दिष्टा वर्तते, जातिपक्षः न स्वीक्रियते। तदानीं तकारव्यक्तिः एकम् उदाहरणं स्वीक्रियते। तकारव्यक्तिः एकैव भवति। तदानीं एकस्य तकारस्य झल्त्वं, तस्मिन्नेव काले अपरस्य तकारस्य झल्त्वं नास्ति। तदानीम् अवात्ताम्, अवात् स ताम्। एवं स्थिते लुङि चिलि चिलेः सिच्, अवात् स ताम्, झलो झलि झलः परस्य सस्य लोपस्यात्, सकारलोपः कर्तव्यः। परन्तु व्यक्तिपक्षे एकस्य तकारस्य झल्त्वं, तर्हि झल् परत्वाभावेन झलो झलि इति सलोपः न स्यात्। तथा मास्तु, झलो झलि इति विधान सामर्थ्यात् सलोपः सिद्ध्यति इति वक्तुं न शक्यते। कुतः? झलो झलि इति सूत्रम् अन्यत्र चरितार्थं वर्तते। कुत्र? अबुद्ध एकं रूपं स्वीकुर्मः। अबुद्ध स त ध धकारः वर्तते। झलः परस्य सस्य झल् तकारः परत्वेन वर्तते। अतः अबुद्ध इत्यत्र झलो झलि इति सूत्रस्य चारितार्थ्येन अवात्ताम् इत्यत्र सकारलोपः न स्यात्। यत्र एतन्नास्ति अवन्, यत्र एतन्नास्ति अण् सवर्णान् गृह्णाति इति भाष्यम्।
यत्र एतन्नास्ति एतत् नास्ति यत्र आकृतिपक्षस्य ग्रहणं नास्ति तर्हि अन् सवर्णान् गृह्णाति अन् सवर्णस्य ग्राहकः इत्युक्तावपि इष्टसिद्धिर्न भवति इति अस्य भाष्यस्य अभिप्रायः। अतः अवश्यं जातिपक्षः हल्षु स्वीकार्यः। पुनः शंका जायते ककारादिव्यक्त्योः परस्परं भेदः वर्तते। कथं भेदः? उच्चारणभेदेन। यदा भेदः वर्तते अर्थात् कत्वादिजातो प्रमाणं नास्ति इति चिन्तयति सः आक्षेपं करोति। एवञ्च ककारादिव्यक्त्योः परस्परं भेदस्य सत्त्वेन तकारव्यक्तीनां कथं जल्त्वम् अवाप्ताम् इत्यादौ सलोपः कथं भवति इति शंका। तस्य समाधानमुच्यते। किमुक्तं भाष्ये? अनेकान्तो हि अनन्यत्वकरः। अनेकान्तः, अनेकान्तः नाम एकान्तः नियतः भेदः। अनेकान्तः अनियतः, अनियतः भेदः अन्यत्वकरः न भवति, अन्यत्वं न करोति। अर्थात् अभेदक धर्म समानाधिकरणः भेदक धर्मः, सः अनियतः भेदः। अर्थात् तत्र अभेद बुद्धिः वर्तते, भेद बुद्धिरपि वर्तते, केवलं भेद बुद्धिः नास्ति। तदानीं अन्यत्वकरः न भवति, अर्थात् भेद बुद्धिं न जनयति। ककार व्यक्तिस्थले सोऽयं ककारः, अयमेकः ककारः, अयमेकः ककारः, तथापि प्रत्यभिज्ञा जाता। सोऽयं ककारः प्रत्यभिज्ञया अभेदः, उच्चारण भेदेन भेदः वर्तते। एवञ्च अभेदक धर्म समानाधिकरणः भेदक धर्मः, अयं भेद बुद्धिं नैव जनयति। यत्र गोत्वम् अश्वत्वम् अथवा अश्त्वं हल्त्वम् अत्वम् यत्वम् एवमुच्यते तर्हि नियतः भेदः, तत्र भेदबुद्धिः भवति। एतादृशस्थले भेदबुद्धिः नैव भवति। वर्णसमाम्नाये आकृतिपक्षः यथा अक्षु एवमेव हल्ष्वपि इत्युक्तम्। इदानीम् आक्षेपः क्रियते। वृत्तित्रयं द्रुता मध्यमा विलम्बिता इति। तत्र शंका क्रियते। द्रुत विलम्बितयोश्च अनुपदेशात् मन्यामहे आकृतिग्रहणात् सिद्धम् इति। द्रुत विलम्बितयोश्च अनुपदेशात् आकृतिग्रहणात् सिद्धं नाम जातिपक्षाश्रयणेन एतत् सिद्ध्यति। किं सिद्ध्यति? द्रुत विलम्बितयोरपि मध्यमावृत्तौ पाठः कृतः इति चिन्तयामः। तदानीं द्रुतस्य विलम्बितस्य च ग्रहणं भविष्यति। कुतः भविष्यति? आकृतिग्रहणात् सिद्धम् इति। प्रयोगार्थे तु मध्यमा इति किल, प्रयोगदशायां मध्यमा वृत्तिः। एवञ्च अंसु व्यक्तिनिर्देशः वर्तते। तथापि ग्रहणकशास्त्रेण, ग्रहणकशास्त्रं किम्? अनुदित्सवर्णस्य च प्रत्ययः, तेन वृत्तिभिन्नस्य ग्रहणं भवति। कुत्र? अंसु। परन्तु हल्षु हलाम् अन्त्वं नास्ति, तन्न सिद्ध्यति। अतः अवश्यम् आकृतिपक्षः ग्राह्यः इति। तथा उक्ते सति पुनः शंका क्रियते। वृत्तिहेतुकं पृथक्त्वं वर्णानां नोपपद्यते। वृत्तिहेतुकं वृत्तिभेदेन भेदः केषां? वर्णानां। वृत्तिः नाम कालप्रमाणम्। द्रुता तस्य कालप्रमाणं, मध्यमायाः कालप्रमाणम् अन्यत्, एवं विलम्बितस्य कालप्रमाणम् अन्यत् भवति।
एवञ्च वृत्तिभेदात् वृत्तिहेतुकं पार्थक्यं वर्णानां नोपपद्यते। यदि स्यात् तर्हि यथा रामैः तत्र ऐस् भवति तद्वत् खट्वाभिः अत्रापि ऐस् प्राप्नोति। तद्वारणाय किं वक्तव्यं? तस्य वारणं कर्तव्यं, तद्व्यावृत्तिः कार्या, तदर्थं तपरनिर्देशः कर्तव्यः इति केनचित् शङ्का कृता। समादधाति अतोभिस ऐस् अतः इति तपरनिर्देशः वर्तते। अपूर्वतया कार्यं वा नैव कर्तव्यम्। अतः कुत्र गौरवं वर्तते? व्यक्तिपक्षः व्यक्तिपक्षे अन्-सवर्णान् गृह्णाति इति प्रसज्यते। सूत्रप्रत्याख्यानपक्षे आकृतिग्रहणात् अन्ग्रहणमपरिभाष्यम् आकृतिग्रहणात् सिद्धम् इत्युक्तं किल? तत्पक्षेऽपि अकारेण आकारादीनां ग्रहणं प्रसज्यते। तद्वारणाय तपरनिर्देशः आवश्यकः। तपरनिर्देशः कृतः अतोभिस ऐस् इत्यादि रीत्या। एवं जातिपक्षः अवश्यम् अङ्गीकार्यः इत्युक्तम्। यदा जातिपक्षः स्वीकृतः तदानीम् अन्ग्रहणस्य अपेक्षा नास्ति। भवतु अन् इति मास्तु, इदानीम् उदित् तत् आवश्यकं वा इति। उदिद्ग्रहणं कर्तव्यम्। कुचुटुतुपु एते उदितः इति प्राचां संज्ञा। एवञ्च जातिपक्षेण सर्वेषां प्रसङ्गः तद्वारणाय तपरकरणम् आवश्यकं वर्तते। तदेव उक्तम् ऐवन् सूत्रभाष्ये पूर्वं प्रतिपादितं वर्तते। तद्वच्च तपरकरणम् एवञ्च कृत्वा तपराः क्रियन्ते आकृतिग्रहणेन अतिप्रसक्तमिति कृत्वा इति। योऽयम् अंशः पाठितः स एव तद्वच्च तपरकरणम् एवञ्च कृत्वा तपराः क्रियन्ते। कुतः क्रियन्ते? आकृतिग्रहणेन अतिप्रसक्तम् इति कृत्वा। अतः जातिपक्षः सिद्धान्तितः। इदानीं तपरस्तत्कालस्य इति सूत्रं व्याख्यायते। तपरः तत्कालस्य ग्राहकः इति। अत्र प्रश्नः क्रियते, अयुक्तोऽयं निर्देशः तत्कालस्येति। तत्कालस्य इति निर्देशः अयुक्तः इति। कुतः अयुक्तः? अयुक्तः न युक्तः, अयुक्तः। युज् धातोः युजिर्योगी, तस्मात् धातोः कर्मणि क्तप्रत्ययः। तस्य को अर्थः? युज् धातोः सम्बन्धः अर्थः। सम्बन्धः द्विष्ठः भवति, द्वयोः तिष्ठति। अतः द्विष्ठत्वेन तदभावः अपि उभयनिरूप्यः भवति। अतः केन अयुक्तः इति आकांक्षा जायते। तदानीं सम्बन्ध्यन्तराकांक्षायां न्यायेन इति पदम् अध्याह्रियते। एवञ्च अयुक्तः न्यायेन अयुक्तः अर्थात् असम्बद्धः निर्देशः न्यायेन असम्बद्धः निर्देशः इति। परन्तु न्यायेन इति पदं नैव प्रयुक्तं किल इत्युक्तौ निष्ठान्त युज् धातुः सर्वत्र न्यायसम्बन्धिन्येव प्रयुज्यते। इयं प्रसिद्धिः। एवञ्च न्यायेन इति प्रयोगः न कृतः। यथा वर्षति इत्युच्यते, वर्षति इत्युक्तौ जलम् इति वक्तव्यं वा? न, अपेक्षः नास्ति। तद्वत् प्रकृतेऽपि। अत्र प्रश्नः निर्देशः कथमयुक्तः इति।
कः निर्देशः तत्कालः तत्कालस्य इति निर्देशः अयुक्तः तत्र हेतुः सः कालः यस्य सः तत्कालः इति किल एकः विग्रहः सः कालः यस्य सः तत्कालः सः इति तच्छब्दः वर्तते सः प्रथमान्तं कालः प्रथमान्तं नाम तच्छब्देन यस्य परामर्शः तस्य कालसामानाधिकरण्यम् अपेक्ष्यते कालसामानाधिकरण्येन तच्छब्दः उपात्तः तः परः यस्मात् तपरः तच्छब्देन यदि नाम सः परः यस्मात् तच्छब्देन यदि वर्णः स्वीक्रियेत वर्णः कालः न भवति वर्णः द्रव्यं भवति कालः क्रिया भवति कालः क्रिया इति एकं मतम् एवञ्च वर्णवाचिनः तच्छब्दस्य कालवाचिना सह सामानाधिकरण्यं न युज्यते अतः तच्छब्देन कः ग्राह्यः इति प्रश्नः कथं तर्हि निर्देशः तत्कालकालस्य इति समाधानम् उक्तम् तर्हि तत्कालः इत्युक्तौ नोपपद्यते तर्हि भवतु तत्कालकालस्य तस्य कालः तत्कालः तत्कालः कालः यस्य सः तत्कालकालः अथवा तत्कालः तत्कालः कालः यस्य सः तत्र कथम् इदानीं समन्वयः इत्युक्तौ वर्णः कालः तत्कालः तस्य कालः तत्कालः तत्कालः कालः यस्य सः पुनः तत्कालः तत्र एकस्य वर्णस्य परिच्छेदिका काचित् क्रिया वर्तते एकस्य वर्णस्य परिच्छेदिका क्रिया क्रिया नाम कालः निमेषादिकालवशात् एकः वर्णः परिच्छिद्यते अतः वर्णस्य परिच्छेदिका काचित् क्रिया इति चिन्तयामः तज्जातीय क्रिया यदि अन्यस्य वर्तते तर्हि स एव तत्कालकालः तर्हि समन्वयः जातः परन्तु तत्कालकालः इति निर्देशः नास्ति तत्काल एव इति वर्तते इत्युक्तौ सिद्धान्ते वदति तत्कालकालः इति निर्देशस्य आवश्यकता नास्ति तत्कालः इति पदेनैव अयमर्थः सिद्ध्यति कथं सिद्ध्यति उष्ट्रमुखमिव मुखं यस्य सः किमुच्यते उष्ट्रमुखः इत्युच्यते उत्तरपदस्य लोपः एवं प्रकृतेपि तत्कालकालः तत्कालः कालः यस्य सः उत्तरपद लोपः समाधानान्तरमुच्यते साहचर्य ताच्छब्द्यं कालसहचरितः वर्णोऽपि काल एव भवति इति लक्षणया अतः कालशब्देन अत्र किमुच्यते सर्वत्र परिच्छेदिका क्रियैव परन्तु वर्णः कालः अथवा परिच्छिन्नः अयं वर्णः इति अर्धे भेदः नास्ति परन्तु अत्र पक्षद्वयं विवेचितं वर्तते कथम् अत्र विवरणम् इत्युक्तौ विचारयामः अत्र अस्मिन् पक्षे वर्णपरामर्शयोग्यः तच्छब्दः वर्तते तेन साहचर्यात् कालः परामृश्यते सः कालः यस्य सः नाम वर्णसमवेता क्रिया उच्यते वर्णसमवेता क्रिया का क्रिया परिच्छेदिका क्रिया वर्णपरिच्छेदिका क्रिया अत्र तच्छब्देन साहचर्यात् परामृश्यते एवञ्च पश्यन्तु तत्र सुवर्णस्य
परिच्छेदकं किञ्चित् पाषाणं वर्तते इति चिन्तयामः। अस्मादि परिच्छेदकं ताम्रादि वर्तते। तत्र नियतपरिमाणं यावत् परिमाणम् अपेक्ष्यते तावत् परिमाणं तस्यापि वर्तते। एवञ्च तेन एतत् परिच्छिन्नम्, एतेन अन्यत् परिच्छिद्यते सुवर्णम्। एवं तदेव दृष्टान्तः प्रदर्श्यते। यथा नियतपरिमाणेन ताम्रादिना तुलितं वर्तते अस्मादि, यथा तदेव परिच्छेदकं भवति। कस्य परिच्छेदकं भवति? सुवर्णस्य परिच्छेदकं भवति। नाम ताम्रादिना परिच्छिन्नम् अस्मादि परिच्छेदकं भवति। नाम परिच्छिन्नस्यैव परिच्छेदकत्वमपि। प्रकृते समन्वयः कथं? निमेषादिक्रियया परिच्छिन्ना वर्णोच्चारण क्रिया, वर्णः न वर्णोच्चारण क्रिया। इयं वर्णान्तरोच्चारण क्रियायाः परिच्छेदिका भवति। अर्थात् एका वर्णोच्चारण क्रिया निमेषादि क्रियया परिच्छिन्ना वर्णान्तरोच्चारण क्रियायाः परिच्छेदिका भवति। अर्थात् एकस्यैव परिच्छिन्नत्वम् एवमेव परिच्छेदकत्वम् यथा दृष्टान्ते प्रदर्शितः एवमेव अत्रापि उभयं संगच्छते इति व्याख्यानद्वयम्। पूर्वव्याख्यानमस्ति। पूर्वव्याख्याने वर्णस्य परिच्छेदकत्वम्, अस्मिन् व्याख्याने वर्णोच्चारण क्रियायाः परिच्छेदकत्वम्। आद्यव्याख्याने वर्ण एव उपचारात् परिच्छेदकः, द्वितीयव्याख्याने वर्णोच्चारण क्रिया तस्याः परिच्छेदकत्वम्। प्रथमव्याख्याने उत्तरपदलोपः, द्वितीयव्याख्याने ताच्छब्द्यं नाम लक्षणा स्वीक्रियते। एवं समन्वयः। किं पुनरिदं नियमार्थम् आहोस्वित् प्रापकम् तपरस्तत्कालस्य इति नियमाय कल्पते वा आहोस्वित् प्रापकम्? प्रापकं नाम स्वतन्त्रविधिः, स्वतन्त्रविधायकम् इति। तत्र उभयं कथम् आगच्छति? अनुदित् सूत्रात् अन्ग्रहणम् अनुवर्तते वा न वा इति प्रश्नः। यदा अन्ग्रहणम् अनुवर्तते इति पक्षं स्वीकुर्मः तदानीं पूर्वसूत्रेणैव ग्राहकत्वं सिद्ध्यति, सवर्णग्राहकत्वं। तर्हि तपरसूत्रं नियमाय कल्पते, तत्कालिकानामेव ग्रहणम् इति। यदि अन्ग्रहणं नानुवर्तते तर्हि अन्स्थले अनंस्थले च उभयत्र विध्यर्थं तपरसूत्रम्। तत्र प्रश्नः क्रियते, कश्चात्र विशेषः? नाम नियमपक्षे अथवा विधिपक्षे किं वैलक्षण्यं, कः विशेषः इति। नियमपक्षे दोषाः उच्यन्ते दीर्घग्रहणे स्वरभिन्न अग्रहणम् इति। तपरः अण् तत्कालस्यैव ग्राहकः इत्युक्तम्। तदानीं तपर अनन् वर्तते दीर्घः, तपर अनन् दीर्घः कुत्र? वृद्धिरादैच् आत्। तपरसूत्रं तत्र न प्रवर्तते। अतः कुतः अन्न भवति? गुणानां भेदकत्वेन तत्र उदात्तानुदात्तादीनां ग्रहणं न भवेत्। अतः आकारेण उदात्तादीनां ग्रहणं न भवति इति नियमपक्षे दोषः उक्तः। विधिपक्षे दोषः उच्यते। अस्तु तर्हि प्रापकम्
इत्युक्तौ दोषः उच्यते। ह्रस्वग्रहणे दीर्घप्लुतयोः प्रतिषेधः वक्तव्यः। कुतः? विधिपक्षः अन् स्वसवर्णस्य ग्राहकः, तर्हि दीर्घप्लुतयोरपि ग्राहकत्वं, तदानीं तयोः नाम दीर्घस्य प्लुतस्य च प्रतिषेधः वक्तव्यः। एवम् अन्ग्रहणस्य अननुवृत्तौ तपरः अण् अनन् च उभयमपि तत्कालस्य ग्राहकः इति तपरस्तत्कालस्य इति सूत्रं विधिसूत्रं भवति। तदानीम् अतोभिस ऐस् ह्रस्वस्थले दीर्घप्लुतयोरपि ग्रहणं प्राप्नोति, तयोः प्रतिषेधः वक्तव्यः। तपर सूत्रं व्यर्थं भवति किल इत्युक्तौ तपरसूत्रम् अन्यत्र चरितार्थं कुत्र? अणनि अन् भिन्नस्थले चरितार्थं वर्तते इत्युक्तौ समादधाति न वक्तव्यं दीर्घप्लुतयोः प्रतिषेधो वक्तव्यः इति वचनस्य आवश्यकता नास्ति। कुतः नास्ति? विप्रतिषेधात् सिद्धम् इति। अन् सवर्णग्राहकः अन् सवर्णस्य इति ह्रस्व अतपरस्थले चरितार्थं भवति तद्वचनं। तपरसूत्रं दीर्घतपरस्थले चरितार्थं भवति। इदानीं तपर ह्रस्वस्थले अतोभिस ऐस् इत्यादौ उभयं प्रवर्तते, तर्हि परत्वात् तपरसूत्रमेव भवति। अतः तत्कालिकानामेव ग्रहणं भवति, दीर्घप्लुतयोः ग्रहणमेव नास्ति इति तत्प्रतिषेधः अनावश्यकः इति समाहितम्। तपर अन्विषये परत्वात् तपरसूत्रं प्रवर्तते, तत्कालिकानामेव ग्रहणं भवति, अतत्कालिकानां व्यावृत्तिः इत्युक्तम्। इदानीं शङ्कते द्रुतायां तपरकरणं कृतं, द्रुतायां तपरकरणं, तर्हि मध्यमायाः विलम्बितायाः ग्रहणं न स्यात्। कुतः न स्यात्? कालभेदात्। द्रुत मध्यमा विलम्बिता तत्र कालभेदः वर्तते। कथं वर्तते इत्युक्तौ अभ्यासार्थे द्रुतावृत्तिः, प्रयोगार्थे तु मध्यमा, शिष्यानामुपदेशार्थे वृत्तिरिष्टा विलम्बिता। एवं तिस्रः वृत्तयः प्रोक्ताः, कालभेदः वर्तते इत्युक्तौ समाधानमुच्यते सिद्धमेतत्। द्रुतादिषु सवर्णग्राहकत्वं सिद्ध्यति। कथम्? अवस्थिताः इत्युक्तम्। अवस्थिताः वर्णाः इति। वर्णाः अवस्थिताः नाम नियतकालाः, तत्र भेदः नास्ति, नियतकालाः। तर्हि वृत्तिभेदः अभ्यासार्थे द्रुत, प्रयोगार्थे मध्यमा, शिष्यानाम् उपदेशार्थे विलम्बिता वृत्तिः इति कथम् इत्युक्तौ एक एव वर्णः, कालभेदः नास्ति, तथापि चिराचिरकालोच्चारणजनक यत्नः वर्तते। तद् यत्नवशात् वृत्तयः भिद्यन्ते, न तु वर्णानां भेदः, वृत्तिभेदः न तु वर्णभेदः। अर्थात् वैकृति वृत्तिभेदः नाम वैकृतध्वनिभेदः, वैकृतिध्वनिभेदः वर्णस्वरूपभेदकः नैव भवति। तत्र दृष्टान्तः प्रदर्श्यते। एकमेव अध्वानं कश्चित् आशु गच्छति, कश्चित् चिरेण, कश्चित् चिरतरेण, परन्तु मार्गः कियान् इत्युक्तौ तस्य विपरिणामः नैव भवति। केवलं गन्तॄणाम् आलस्यादिना गतिक्रियायाः भेदः, मार्गभेदः अस्ति वा? मार्गभेदः नास्ति। एवमेव वर्णस्य भेदः नास्ति,
ఆలస్యాదిన ఉచ్చారణ క్రియాతః వైకృత ధ్వని భేదః అయం వైకృత ధ్వనిః వర్ణస్వరూప భేదకః నైవ భవతి. ఏవముక్తే పునః కశ్చిత్ ఏవం వదతి దృష్టాంత దార్ష్టాంతికయోః వైషమ్యం వర్తతే. దృష్టాంతః బ్రజిక్రియా దృష్టాంతత్వేన ప్రదర్శితా వర్తతే. తత్ర అధికరణం కిం మార్గః తస్య వృద్ధిర్వా హ్రాసో వా న భవతి పరంతు వర్ణాః ప్రయత్నజన్యాః. ప్రయత్నభేదే ఉచ్చారణభేదः వర్తతే. ఉచ్చారణభేదే వర్ణస్య వృద్ధిః అథవా వర్ణస్య హ్రాసः భవతి. ఏవముక్తే సిద్ధాంతయతే భవతా కేన అభిప్రాయేణ ఏతత్ సర్వం ఉచ్యతే లౌకిక ధ్వన్యాత్మక శబ్దం ఆశ్రిత్య. పరంతు వైయాకరణాః నిత్యశబ్దవాదినः. బహువారం ఏతత్ పూర్వం ప్రస్తుతం వర్తతే. స్ఫోటాత్మక శబ్దస్యైవ వైయాకరణాః వాచకత్వం అంగీకుర్వంతి. ప్రాకృతధ్వనిః స్ఫోటః వైకృతధ్వనిః. ప్రాకృతధ్వనినా నిత్యః ఆంతరః కశ్చన శబ్దః అభివ్యజ్యతే తస్యైవ వాచకత్వం తస్యైవ నిత్యత్వం. తదనంతరం జాయతే వైకృతధ్వనిః. వైకృతధ్వనిః కిం కరోతి స్ఫోటం కంచిత్ కాలపర్యంతం అవస్థాపయతి. అతః వైకృతధ్వని భేదేపి వర్ణస్వరూపభేదः నైవ వర్తతే. అనంతరం సూత్రం ఆదిరంచేన సహేత. అత్ర సంజ్ఞా సంజ్ఞి నిర్దేశः అస్తి వా న వా ఇది చింతనీయం. వృద్ధిరాదయేచ్ తత్ర సంజ్ఞా సంజ్ఞి నిర్దేశः. కుతః సంజ్ఞాయాః సంజ్ఞినశ్చ సమాన విభక్తికత్వం. అత్ర సూత్రే సంజ్ఞా సంజ్ఞి నిర్దేశः అత్ర నాస్తి. అతః సూత్రార్థబోధः న జాయతే इति आक्षेपः. आक्षेपे उच्यते आदिरंचेन सहेतेति असंप्रत्ययः इति शंका. आदिरंचेन सहेत इत्यनेन असंप्रत्ययः बुद्धिः नैव जायते. केषां संज्ञिनः कुतः अनिर्देशात्. अनिर्देशात् संज्ञिनः असंप्रत्ययः. एवं आक्षेपः कृतः. कृते सिद्धम् इति समाधानमुच्यते. अत्र न्यासः क्रियते. कथं न्यासः? आदिरितासः तन्मध्यस्य इति वचनं क्रियते. आदिरंचेन सहेत इति सूत्रस्य स्थाने आदिरितासः तन्मध्यस्य इति न्यासः. आदिः अंचेन इतासः उच्चार्यमाणः स्वस्य रूपस्य ग्राहकः तत् मध्यानाञ्च इति. आदिः अंचेन आदिः इतासः तत् मध्यस्य इति. मध्यगानां संज्ञा स्वं रूपं स्वमिति अनुवर्तते. स्वस्यापि संज्ञा. एवं रीत्या संज्ञा संज्ञि भावः ज्ञायते. ततः उच्यते यथा न्यासेन अर्थात् आदिरंचेन सहेत एवमेव भवतु संबंधि शब्दैर्वा तुल्यम्. संबंधि शब्दौ एतौ आदिः अंच्यः इति. लोके मातरि वर्तितव्यं पितरि शुश्रूषितव्यम् इत्युक्तौ स्वस्यां मातरि अथवा स्वस्यां पितरि वर्तितव्यम् इति वक्तव्यं वा न. एतौ संबंधि शब्दौ गम्यते. या यस्य माता यः यस्य पिता. एवमेव प्रकृते आदिः अंत्यः इति उभौ शब्दौ संबंधि शब्दौ. संज्ञाबोधकेन अंत्यसमभिव्याहृत इच्छब्द सहित आदिशब्देन संज्ञे आक्षिप्यते. आद्यन्तौ मध्यापेक्षौ. अतः मध्यमानां संज्ञितं
संज्ञत्वं स्वम् इत्यनुवर्तते। अतः अंचेन इतासहितः आदिः मध्यकानां स्वस्य च संज्ञा स्यात् इति। समाधानान्तरमुच्यते अथवा अवयववाचकाभ्याम् आद्यन्तशब्दाभ्याम्। आदिशब्दः अवयववाचकः, अन्त्यशब्दः अवयवशब्दः अवयववाचकः, तेन समुदायः आक्षिप्यते। आदिशब्दः एवं अन्त्यशब्दः उभावपि अवयववाचकौ, अतः तेन समुदायः आक्षिप्यते। अतः आदेरपि ग्रहणम् इति। समाधानान्तरम्